ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलविक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्णाशय निर्णाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्णाशय निर्णाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकाणां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णो पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराहः पृथिवीतले दिशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्मेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणे इन्द्रवज्रेण बलरूपे तेजोधारिणे यमदण्डेन बलरूपे तेजोधारिणे वरुणपाशेन बलरूपे तेजोधारिणे कुबेरागदजा बलरूपे तेजोधारिणे गरुडपक्षवातेन बालरूपे तेजोधारिणे आदित्यरश्मिर बलरूप तेजोधारिणे अघोमन्त्रे बलरूपे तेजोधारिणे नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणे मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणे मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। तपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहये च न ग्रहा सर्वतः स्थिताः कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतये प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलविक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्णाशय निर्णाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्णाशय निर्णाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज। सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकानां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णु पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराह पृथिवीतले दिशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्वेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणे इन्द्रवज्रेण बलरूपे तेजोधारिणे यमदण्डेन बलरूपे तेजोधारिणे वरुणपाशेन बलरूपे तेजोधारिणे कुबेरागदजा बलरूपे तेजोधारिणे गरुडपक्षवातेन बालरूपे तेजोधारिणे आदित्यरश्मिर बलरूप तेजोधारिणे अघोमन्त्रे बलरूपे तेजोधारिणे नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणे मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणे मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहये च न ग्रहा सर्वतः स्थिताः कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतये प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलवीक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्णाशय निर्णाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्णाशय निर्णाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकानां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णु पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराह पृथिवीतले दिशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा। इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्वेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणे इन्द्रवज्रेण बलरूपे तेजोधारिणे यमदण्डेन बलरूपे तेजोधारिणी वरुणपाशेन बलरूपे तेजोधारिणी कुबेरागदजा बलरूपे तेजोधारिणी गरुडपक्षवातेन बालरूपे तेजोधारिणी आदित्यरश्मिर बलरूप तेजोधारिणी अघोमन्त्रे बलरूपे तेजोधारिणी नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणी मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणी मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहये च न ग्रहा सर्वतः स्थिताः। कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतजेत्यते प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलवीक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्नाशय निर्नाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालत्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्नाशय निर्नाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकाणां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णो पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराहः पृथिवीतले दिशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा। इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्वेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणे इन्द्रवज्रेण बलरूपे तेजोधारिणे यमदण्डेन बलरूपे तेजोधारिणी वरुणपाशेन बलरूपे तेजोधारिणी कुबेरागदजा बलरूपे तेजोधारिणी गरुडपक्षवातेन बालरूपे तेजोधारिणी आदित्यरश्मिर बलरूप तेजोधारिणी अघोमन्त्रे बलरूपे तेजोधारिणी नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणी मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणी। मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये। अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहे च न ग्रहा सर्वतः स्थिताः। कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः। एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतये प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलविक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्णाशय निर्णाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्णाशय निर्णाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकाणां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णो पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराहः पृथिवीतले दिशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा। इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्वेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणे इन्द्रवज्रेण बलरूपे तेजोधारिणे यमदण्डेन बलरूपे तेजोधारिणे वरुणपाशेन बलरूपे तेजोधारिणे कुबेरागदजा बलरूपे तेजोधारिणे गरुडपक्षवातेन बालरूपे तेजोधारिणे आदित्यरश्मिर बलरूप तेजोधारिणे अघोमन्त्रे बलरूपे तेजोधारिणे नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणे मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणे मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये। अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहे च न ग्रहा सर्वतः स्थिताः। कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः। एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतये प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलविक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्णाशय निर्णाशय। गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्नाशय निर्नाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकाणां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णो पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराहः पृथिवीतले विशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्वेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणे इन्द्रवज्रेण बलरूपे तेजोधारिणे यमदण्डेन बलरूपे तेजोधारिणे वरुणपाशेन बलरूपे तेजोधारिणे कुबेरागदजा बलरूपे तेजोधारिणे गरुडपक्षवातेन बालरूपे तेजोधारिणे आदित्यरश्मिर बलरूप तेजोधारिणे अघोमन्त्रे बलरूपे तेजोधारिणे नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणे मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणे मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहये च न ग्रहा सर्वतः स्थिताः कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतये प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलवीक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्नाशय निर्नाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्नाशय निर्नाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकाणां नाशय नाशय नमो विघ्नहन्त्रे। सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णो पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराहः पृथिवीतले दिशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्मेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणे इन्द्रवज्रेण बलरूपे तेजोधारिणे यमदण्डेन बलरूपे तेजोधारिणे वरुणपाशेन बलरूपे तेजोधारिणे कुबेरागदजा बलरूपे तेजोधारिणे गरुडपक्षवातेन बालरूपे तेजोधारिणे आदित्यरश्मिर बलरूप तेजोधारिणे अघोमन्त्रे बलरूपे तेजोधारिणे नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणे मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणे मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहये च न ग्रहा सर्वतः स्थिताः कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतये प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलवीक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्णाशय निर्णाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्णाशय निर्णाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकाणां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णो पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराहः पृथिवीतले दिशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्मेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणी इन्द्रवज्रेण बलरूपे तेजोधारिणी यमदण्डेन बलरूपे तेजोधारिणी वरुणपाशेन बलरूपे तेजोधारिणी कुबेरागदजा बलरूपे तेजोधारिणी गरुडपक्षवातेन बालरूपे तेजोधारिणी आदित्यरश्मिर बलरूप तेजोधारिणी अघोमन्त्रे बलरूपे तेजोधारिणी नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणी मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणी मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहये च न ग्रहा सर्वतः स्थिताः कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतयेत्यते प्रियाः। ॐ नमः इति। ॐ गङ्गणपतये नमः। अन्तः परं प्रवक्ष्यामि सर्वदुष्टं निवारय निवारय। ॐ नमो भगवते अपरिमितबलवीक्रपराक्रमाय सर्वदुष्टविघ्नान् विनाशाय निर्णाशय निर्णाशय गजवक्त्राय तेजोरूपाय ते नमः। माणिककनकवज्रवैडूर्यालक्तशरीराय अनन्तकुलीकवासुकये तक्षकाय महापद्मकर्कोटकाय विघ्नान् विनाशाय विनाशाय निर्णाशय निर्णाशय लम्बोदराय महोदराय त्रिनेत्राय त्रिशूलहस्ताय एकदंष्ट्राय चतुर्भुजाय सर्वभूत प्रेत पिशाच सुर यक्षस राक्षस डाकिनी योगिनी खेचरीणां सन्त्रासज सन्त्रासज सर्वकिल्बिषाणां हन हन सर्वदुष्टानां प्रमशय प्रमशय सर्वरोगरुजां दह दह सर्वव्याधीनां दह दह दर्वदुष्टदानवघातय घातय सिंहाकाणां नाशय नाशय नमो विघ्नहन्त्रे सर्वविघ्नविनाशिने सर्वदोषान्नित्य उपद्रवेभ्यः स्वाहा। ममाग्रे जितो विष्णु पृष्ठे चेवति केशवः गोविन्दो दक्षिणे पार्श्वे वामे तु मधुसूदनः उपरिष्टातु वैकुण्ठो वराहः पृथिवीतले विशिष्टविदिष्टैव सर्वं रक्षतु वामनः। यच्छान्तिष्ठतवो वा जाग्रतः सर्वतो विपा नारसिंहे कृते गुप्तो वासुदेवो महामयम्। छिद्यते वेतालो वा यक्षो वा राक्षसो वा ब्रह्मराक्षसो वा चण्डो वा प्रचण्डो वा महामातङ्गो वा इमां विद्या ममात्मरक्षणार्थम् एनेन शत्रुर्नारमृत्यो कालमृत्युर्बाध्यते सर्वशत्रूणां हृदये मर्वेभ्यः स्वाहा। ॐ नमो भगवते सिद्धे वरसिद्धे सिद्धचामुण्डेन बलरूपेण तेजोधारिणे रुद्रत्रिशूलेन बलरूपे तेजोधारिणी इन्द्रवज्रेण बलरूपे तेजोधारिणी यमदण्डेन बलरूपे तेजोधारिणी वरुणपाशेन बलरूपे तेजोधारिणी कुबेरागदजा बलरूपे तेजोधारिणी गरुडपक्षवातेन बालरूपे तेजोधारिणी आदित्यरश्मिर बलरूप तेजोधारिणी अघोमन्त्रे बलरूपे तेजोधारिणी नमः सूर्याय सिद्धचामुण्डेन बलरूपेण तेजोधारिणी मम रक्ष रक्ष। ॐ नमः सूर्याय सिद्धचामुण्डे बलरूपे तेजोधारिणी मम रक्ष रक्ष सर्वदोषभयोपद्रवेभ्यः। अपस्मारग्रहा दुष्टा सर्वेऽपि ग्रध्वजाः गर्भबालग्रहा चेन नानारोगेष्टजाजये अन्तरिक्षागता चैव स्वर्गे च ग्रहोत्तमाः भूपालाग्रहये च न ग्रहा सर्वतः स्थिताः कण्ठे यस्य महाकालो भूषणा यस्य पन्नगाः तेजजास्तस्य देवस्य शान्तिं कुर्वन्तु सर्वदा। भैरवा साधकानाये दोषा बाधन्ति यैः। एषा मन्त्रं प्रवक्ष्यामि तेनां बाध्यं न कुर्वते। एषा भगवती विद्या ग्रहाणां नाशिनी तथा सर्वेषां पाठसिद्धा गणपतजेत्यते प्रियाः। ॐ नमः इति।